इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। श्रीहरिकोटानगरतः CMS-03 इति उपग्रहस्य प्रक्षेपणम् अभवत्। स्वतन्त्रतायाः शताब्दवर्षपर्यन्तं विकसितभारतस्य लक्ष्यं साधयितुं महिलानां पुरुषाणां च सामूहिकप्रयासानां सहभागित्वस्य च आवाहनं राष्ट्रपतिः द्रौपदी मुर्मुवर्यया कृतम्। बिहार विधानसभा निर्वाचनस्य प्रथमचरणस्य प्रचारः चरमोन्नतौ अस्ति, यत्र NDA महागठबन्धन चेत्येतयोः शीर्षनेतृभिः राज्ये बहुविधसभाः सम्बोधिताः। अपि च क्रिकेट क्रीडायां होवर्ड नगरस्य वेलरिब ओवल इत्यत्र तृतीयायां T20 अन्ताराष्ट्रिय क्रीडायां भारतम् ऑस्ट्रेलियादेशं 5-0 पराजयत। अथ वार्ताः विस्तरेण। राष्ट्रपतिः द्रौपदी मुर्मुः इत्येषा राष्ट्रस्य विकसितदेशः भवेत् इति धिया प्रतिबद्धतां दृढतया प्रकटितवती। सा उक्तवती यत् स्वतन्त्रतायाः शताब्दवर्षपर्यन्तम् एतल्लक्ष्यं साधयितुं महिलानां पुरुषाणां च समानसहभागित्वस्य आवश्यकता भविष्यतीति। अद्य हरिद्वारनगरे पतञ्जलि विश्वविद्यालयस्य द्वितीय दीक्षान्त समारोहं सम्बोधयन्ती राष्ट्रपतिः अवदत् यत् विकसितभारतस्य सङ्कल्पं साधयितुं सामूहिकप्रयासः आवश्यकः अस्ति। महिलाशिक्षायाः महत्त्वं प्रकाशयन्ती श्रीमती मुर्मुः अवदत् यत् शिक्षिताः कन्याः राष्ट्रस्य गौरवं वर्धयन्ति। शिक्षित बेटियां अपनी आंतरिक शक्ति और प्रतिभा से भारत माता का गौरव बढ़ाए। आज समय आ गया है देश को आगे बढ़ने के लिए, क्योंकि यहाँ 140 करोड़ जनसंख्या भारत में है। उनमें से 50% महिलाएं हैं। जो हम सपने देख रहे हैं 2047 तक भारत को विकसित भारत बनाएंगे, तो बेटियां और भाई सभी का सहयोग चाहिए। अद्य राष्ट्रपतिः उत्तराखण्डराज्यस्य त्रिदिवसीयायां यात्रायाम् अस्ति। बिहार विधानसभा निर्वाचनस्य प्रथमचरणीय प्रचारकार्यस्य केवलं दिनद्वयम् एव अवशिष्टम् अस्ति। अतः NDA अथ महागठबन्धन इत्येतयोः तारकप्रचारकाः सम्पूर्णराज्ये जनसभाः सम्बोधयन्तः सन्ति। भोजपुर जनपदस्य आरा क्षेत्रे जनसभां सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् NDA पक्षस्य निर्वाचनघोषणापत्रं बिहारस्य विकासाय निष्ठापूर्वकप्रयत्नस्य प्रतिनिधित्वं करोति। तद्विपरीतं सः महागठबन्धन इत्यस्य घोषणापत्रम् असत्यैः पूरितमस्तीति वर्णितवान्। श्रीमोदी अवदत् यत् NDA इत्यस्य सङ्कल्पपत्रं शिक्षायाः, स्वास्थ्यसेवायाः, वृत्त्यवसराणां च विषयेषु केन्द्रितमस्ति। प्रधानमन्त्री अवदत् यत् मुख्यमन्त्री महिला रोजगार योजनान्तर्गतं 30 लक्षोत्तरैककोट्यधिकाः लाभार्थिनः 10,000 रूप्यकाणाम् आर्थिकसाहाय्यं प्राप्तवन्तः इति। बिहार देश के उन राज्यों में से है जहां सबसे अधिक युवा आबादी है। इसलिए NDA का बहुत जोर बिहार में शिक्षा और कौशल पर है। ये हमारे संकल्प पत्र से भी स्पष्ट होता है। हमारा संकल्प है कि बिहार का युवा बिहार में ही काम करेगा, बिहार का नाम करेगा। जनतादल यूनाइटेड इत्यस्य राष्ट्रियः अध्यक्षः मुख्यमन्त्री च नीतीशकुमारः मुंगेरमण्डलस्य तारापुरक्षेत्रे निर्वाचनसमारोहं सम्बोधयन् अवदत् यत् राष्ट्रियजनतादलं कदापि बिहारस्य विकासं सुनिश्चितं कर्तुं न शक्नोतीति, यतोहि तेषां दलं वंशवादस्य राजनीतौ विश्वसतीति। कांग्रेसपक्षस्य सांसदः राहुल गांधी इत्येषः अकथयत् यत् यदि बिहारराज्ये महागठबन्धनं सत्तां प्राप्स्यति तर्हि उत्तमशिक्षां प्रदास्यतीति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। भारतस्य सर्वाधिकं भारयुतं सम्प्रेषण उपग्रहं CMS-03 GSAT-7R इति अद्य सायंकाले श्रीहरिकोटानगरस्य सतीश धवन अन्तरिक्षकेन्द्रात्
प्रक्षेपितम् अभवत्। अस्य अभियानस्य उद्देश्यं नौसेनायाः सम्प्रेषणवर्धनेन सह दूरस्थेषु प्रदेशेषु डिजिटलाख्यं सम्पर्कं वर्धनञ्च अस्ति। इसरो इत्यनेन अद्य सायं प्रायः 5:30 देशस्य सर्वाधिकं भारयुतं सम्प्रेषण उपग्रहं CMS-03 प्रक्षेपितम्। नवदिल्ल्याम् उदयोन्मुख विज्ञान प्रौद्योगिकी नवान्वेषण सम्मेलनस्य अस्य वर्षस्य उद्घाटनं प्रधानमन्त्री नरेन्द्र मोदी करिष्यति। अस्मिन् अवसरे प्रधानमन्त्री देशे R&D इकोसिस्टम इत्यस्य वर्धनार्थं 1,00,000 कोटि रूप्यकाणाम् अनुसन्धान विकास नवान्वेषण योजना कोषम् अपि उद्घाटयिष्यति। श्वस्तनादारभ्यमाणं त्रिदिवसीयं सम्मेलनम् अस्य मासस्य 5 दिनाङ्के समाप्स्यते। आकाशवाणी संगीत सम्मेलनस्य 67तमं संस्करणम् अद्य देहलीनगरे, मुम्बईनगरे, चेन्नईनगरे च संगीतसभया आरभ्यते। मासपर्यन्ताय आयोजितेऽस्मिन् कार्यक्रमे देशस्य 24 नगरेषु शास्त्रीय संगीतस्य प्रस्तुतयः भविष्यन्ति। संस्कृति मन्त्रालयस्य सहयोगेन प्रसारभारती इत्यनेन अस्य आयोजनं क्रियते। सूचना प्रसारण मन्त्रालयः अवदत् यत् आकाशवाणी संगीत सम्मेलनं भारतस्य सम्मानितासु सांस्कृतिक परम्परासु अन्यतमम् अस्तीति। कैरिबियन देशेषु मादकद्रव्याणां प्रतिरोध कार्यमधिकृत्य सैन्यबलस्य अत्यधिक प्रयोगः अभवदिति उक्त्वा रूसदेशः अमेरिकादेशस्य निन्दाम् अकरोत्। विदेशमन्त्रालयस्य प्रवक्ता मारिया ज़ाखारोवा इत्येषा उक्तवती यत् एतादृशानि कार्याणि संयुक्तराष्ट्रसङ्घस्य अन्ताराष्ट्रिय नियमानाञ्च उल्लङ्घनं कुर्वन्तीति। वेनेजुएला देशस्य सार्वभौमत्वस्य समर्थनं रूसदेशः पुनः दृढीकुर्वन् लैटिन अमेरिका कैरिबियन देशाश्च शान्तिमण्डले एव तिष्ठन्त्विति आग्रहमपि अकरोत्। मेक्सिको देशस्य सोनोरा नगरस्य हारमोल्सिल्लो क्षेत्रे वाल्डो इत्यस्य सुपर मार्केट इत्याख्यायां विपण्यां शनिवासरापराह्णे विस्फोटेन न्यूनातिन्यूनं 23 जनाः मृताः, 11 जनाश्च व्रणिताः। अधिकारिणः मन्यन्ते यत् विस्फोटः आकस्मिकः आसीत् अथ च किमपि हिंसात्मकम् आक्रमणं नासीदिति। मध्य वियतनाम क्षेत्रे विक्रमी वृष्ट्या आकस्मिक जलप्लावनेन च न्यूनातिन्यूनं 35 जनाः मृताः, 5 लुप्ताः, 60 जनाश्च व्रणिताः सन्ति। अद्य अधिकारिणः अवदन् यत् 16,500 गृहाणि जलमग्नानि अभवन्निति। अस्मिन् वर्षे एशियन यूथ गेम्स इत्यस्यां स्पर्धायां भारतं 48 पदकानि प्राप्तवत्। सामाजिक माध्यमे श्री मोदी अलिखत् यत् देशस्य युव क्रीडकाः स्वस्य सर्वोत्तम प्रदर्शनेन क्रीडासु इतिहासं लिखितवन्तः इति। एतेषां क्रीडकानाम् उत्साहः, दृढनिश्चयः, परिश्रमश्च स्पष्टतया दृश्यते इति प्रधानमन्त्री अवदत्। एशियन यूथ गेम्स 2025 इति क्रीडायाः समापनं गत शुक्रवासरे बहरीन नगरे अभवत्। तृतीयायां T20 इति अन्ताराष्ट्रिय क्रिकेट क्रीडायां भारतीय पुरुषदलेन ऑस्ट्रेलिया देशं 5 स्तोभैः पराजयत। अनेन विजयेन 5 T20I इति क्रीडा श्रृंखलायां एकैकाङ्काभ्यां समं जातम्। प्रथमता क्रीडता ऑस्ट्रेलिया दलेन 6 क्रीडकानां हानौ 67,100 धावनाङ्काः रचिताः आसन्। महिलानाम् एकदिवसीय क्रिकेट विश्व चषक स्पर्धामालिकायाः निर्णायकद्वन्द्वे भारतम् अद्य दक्षिण अफ्रीका दलं सम्मुखीकरोति। एषा स्पर्धा नवमुम्बय्यां DY पाटिल क्रीडाङ्गणे क्रीड्यते। वार्तालेखनं यावत् एकस्याः क्रीडिकायाः हानौ भारतीय महिला दलेन 6,100 धावनाङ्काः विरचिताः सन्ति। इतः पूर्वम् उपान्त्यचक्रीय द्वन्द्वे भारतेन ऑस्ट्रेलिया दलं 5 क्रीडकानाम् अवशेषे पराजितम् आसीत्। अन्ते मुख्यवार्ताः पुनरेकवारम्। श्रीहरिकोटा नगरतः CMS-03 इति उपग्रहस्य प्रक्षेपणम् अभवत्। स्वतन्त्रतायाः शताब्दवर्षपर्यन्तं विकसितभारतस्य लक्ष्यं साधयितुं महिलानां पुरुषाणां च सामूहिक प्रयासानां समानभागित्वस्य च आवाहनं राष्ट्रपतिः अकरोत्। बिहार विधानसभा निर्वाचनस्य प्रथमचरणस्य प्रचारः चरमोन्नतौ अस्ति, यत्र NDA महागठबन्धन चेत्येतयोः शीर्षनेतृभिः राज्ये बहुविधसभाः सम्बोधिताः। अपि च क्रिकेट क्रीडायां होबर्ट् नगरस्य बेल्रीव् ओवल इत्यत्र तृतीयायां T20 अन्ताराष्ट्रिय क्रीडायां भारतम् ऑस्ट्रेलिया देशं 5 स्तोभैः पराजयत। इति वार्ताः।